शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। न्यस्ताक्षरा धातुरसेन यत्र न्यस्ताक्षरा धातुरसेन यत्र न्यस्ताक्षरा धातुरसेन यत्र भूर्जत्वचः कुञ्जरबिन्दुशोणाः भूर्जत्वचः कुञ्जरबिन्दुशोणाः भूर्जत्वचः कुञ्जरबिन्दुशोणाः व्रजन्ति विद्याधरसुन्दरीणाम् व्रजन्ति विद्याधरसुन्दरीणाम् व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगम् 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 न्यस्ताक्षराः धातुरसेन यत्र भूर्जत्वचः कुञ्जरबिन्दुशोणाः व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रियया उपयोगम् व्रजन्ति उपयोगं व्रजन्ति के व्रजन्ति भूर्जत्वचः काः त्वक् शब्दः स्त्रीलिङ्गे काः व्रजन्ति भूर्जत्वचः व्रजन्ति कथं भूताः भूर्जत्वचः न्यस्ताक्षराः भूर्जत्वचः पुनः कथं भूताः कुञ्जरबिन्दुशोणाः न्यस्ताक्षराः भूर्जत्वचः उपयोगं व्रजन्ति केन न्यस्ताक्षराः धातुरसेन न्यस्ताक्षराः कया उपयोगं व्रजन्ति अनङ्गलेखक्रियया उपयोगं व्रजन्ति कासाम् अनङ्गलेखक्रियया उपयोगं व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगं व्रजन्ति। तर्हि यत्र धातुरसेन न्यस्ताक्षराः कुञ्जरबिन्दुशोणाः भूर्जत्वचः विद्याधरसुन्दरीणाम् अनङ्गलेखक्रियया उपयोगं व्रजन्ति। नाम अत्र किमुच्यते, यत्र नाम यस्मिन् हिमवति पर्वते, हिमवत्सु नाम हिमवत्पर्वतेषु धातुरसेन, धातवः नाम किं, तत्र गैरिकादिधातवः, सिन्धूरादिकं, सिन्धूरं गैरिकं ज्ञायते वा? गैरिकचूर्णम् इत्युच्यते। गैरिकचूर्णमिति रेड् कलर् मध्ये भवति। वस्तुतः इदानीं यत् मृत्तिकागृहाणि भवन्ति खलु, तत्र यत् रङ्गोलीवत् रेड् कलर् इत्यनेन क्रियते तद् गैरिकाचूर्णेन क्रियते। इदानीं तु अस्माकं पेण्ट् आगतं, रेड् आक्सैड् इति वद् भवति तत्। अनन्तरं सिन्दूरं नाम आरेञ्ज्, तद् ज्ञायते। नाम विभिन्न किं वर्णयुक्तधातवः तत्र भवन्ति प्रवृत्तपरान्तेषु। तादृशधातुरसेन किं नाम इदानीं भूर्जत्वक् नाम ज्ञायते वा? भूर्जपत्रम् इति उच्यते। तद् भूर्पत्रम् इव नाम तत् यथा पूर्वतन मैनुस्क्रिप्ट् यथा ताडपत्रवत् भूर्जपत्रमपि भवति। तत् बहु प्रसिद्धमस्ति, इदानीमपि लभ्यते। मन्त्रशास्त्रेपि भूर्जपत्रस्य बहुधा उपयोगः भवति। तत् किं तालिस्मा इतिवत् तत् कृत्वा स्थापयन्ति, तेन क्रियते, भूर्जपत्रेण एव क्रियते। तर्हि भूर्जपत्रं कदाचित् दृष्टं चेत् तत् कथं भवति, ब्रौनिश् लैट् ब्रौन् मध्ये रेड् डाट्स् अपि भवन्ति तत्र तथा भवति, नाम रेड् एण्ड् ब्रौन् मिक्स्चर् तथा भवति भूर्जपत्रं। तर्हि इदानीं तेषां धातुरसेन, नाम धातवः ये भवन्ति गैरिकादि, सिन्धूरगैरिकादिधातवः, तेषां रसेन न्यस्ताक्षराः नाम अक्षरशब्देन प्रकृते वर्णाः,
तद्वशात् अत्र नानावर्णयुक्ताः भवन्ति इमाः त्वचः। अनन्तरं कुञ्जरबिन्दुशोणाः नाम एतेषां कथमस्ति इत्युक्तौ शोणः नाम किं शोणितम् इत्युच्यते नाम रक्तवर्णयुक्तम् इत्यभिप्रायः। तर्हि कथं कुञ्जरबिन्दुशोणितं नाम कुञ्जरस्य रक्तं नाम कुञ्जरः नाम किं हस्ति हस्तिनः रक्तमिव अत्यन्तं शोणिताः रक्तवर्णयुक्ताः इमाः भूर्जत्वचः कीदृश उपयोगितां व्रजन्ति नाम कथम् उपयुक्ताः भवन्ति इत्युक्तौ विद्याधरसुन्दरीणां नाम विद्याधरः इति तत्र प्रकृते प्रायः इदमभिप्रेतं स्यात् किं विद्यायुक्ताः सुन्दर्यः तासाम् अनङ्गलेखक्रियया अनङ्गः नाम मदनः मन्मथः मन्मथक्रियया नाम किं लव् लेटर्स् अनङ्गलेखक्रियया उपयोगितां व्रजन्ति। ते लव् लेटर्स् अथवा तत्सम्बद्धं रोमाण्टिक् लिटरेचर् यद्भवति तत्सर्वं भूर्जपत्रेषु ते लिखन्ति इति। विद्याधरः योनिषु भवति वा? क्वचित् स्वर्गे यथा गन्धर्वादयः भवन्ति तेषु विद्याधरः अन्यतमः वा इति प्रायः मम भाति यतः पृष्टं। तदेकवारं ददातु किमिति तद्व्याख्या अस्ति खलु व्याख्या अधः। नास्ति अत्रापि लभ्यते वा तथा अस्ति वा इति ममापि विद्याधरशब्देन अमरकोशे एव पश्यामि। तदेव कामरूपी खेचरः इति अस्ति पुष्पदन्तादि कामरूपी खेचरः नाम अन्ततो गत्वा तदेव विद्यां मन्त्रादिकं धरति यः सः विद्याधरः इति अस्मिन् अर्थे विद्यावन्तः इत्यस्मिन् अर्थे विद्याधरः इति भवति। खेचराः इति पुष्पदन्तादिः इत्यपि अस्ति तदपि स्वीकर्तुं शक्यते तदपि सम्यगेव यतः अत्र हिमालयेषु तेषामपि किन्नर किं पुरुषाणामपि किं प्रवासादिकं नाम तेषां तत्र स्थितिः अस्ति इत्यतः तदपि स्वीकर्तुं शक्यते। तर्हि उभयं वा यथा कथञ्चित् वा भवतु उभयमपि कथञ्चित् उपपादयितुं शक्यते। तर्हि तासां सुन्दरीणां मनङ्गलेखक्रियया उपयोगितां भजन्ति भूर्जत्वचः। तर्हि तेषां किमर्थम् उपयोगः क्रियते इत्युक्तौ क्रियायाम् उपयोगः लव् लेटर्स् इत्यादिकं लेखितुं तेषाम् उपयोगः क्रियते इति। न्यस्ताक्षराः आकारान्तस्त्रीलिङ्गे न्यस्ताक्षरा शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं धातुरसेन अकारान्त पुंलिंग धातुरस शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं यत्र अव्ययपदं भूर्जत्वचः ककारान्त स्त्रीलिंग चकारान्त स्त्रीलिंग भूर्जत्वक् शब्दस्य षष्ठी विभक्ति एकवचन षष्ठी विभक्ति किमर्थं भवति? प्रथमा विभक्ति बहुवचनान्तं रूपं कुञ्जर बिन्दुशोणाः आकारान्त स्त्रीलिंग आकार भो सर्वं भूर्जत्वक् शब्दस्य खलु विशेषणः। तर्हि आकारान्त स्त्रीलिंग कुञ्जर बिन्दुशोणाः शब्दस्य
शोणाः शब्दस्य शोणाः शब्दस्य शोणाः किमर्थं शोणाः शब्दस्य शोणाः शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं व्रजन्ति व्रजगतौ इति धातोः लटि प्रथमपुरुषे बहुवचनं विद्याधर सुन्दरीणाम् ईकारान्त स्त्रीलिंग विद्याधर सुंदरी शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपम् अनंगलेख क्रियया आकारान्त स्त्रीलिंग अनंगलेख क्रिया शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपम् उपयोगम अकारान्त पुंलिंग उपयोग शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् न्यस्ताक्षराः न्यस्ताः अक्षराः यस्मिन् यस्यां सा न्यस्ताक्षरा धातुरेव रसः धातूनां रसः धातूनां रसः धातुरसः तेन धातुरसेन भूर्जस्य त्वक् भूर्जत्वक् ताः भूर्जत्वचः कुंजर कुंजरस्य बिन्दवः कुंजरस्य बिन्दवः कुंजरबिन्दवः कुंजरबिन्दवः इव शोणाः कुंजरबिन्दुशोणाः विद्यां धरन्ति इति विद्याधराः विद्याधराणां सुंदरी विद्याधर सुंदरी अनंग अनंगस्य लेखा न अंगः यस्य सः अनंगः अनंगस्य लेखः अनंगलेखः अनंगलेखः अनंगलेखानां क्रिया अनंगलेखानां क्रिया अनंगलेख क्रिया एकवारं वदतु न्यस्ताक्षरा धातुरसेन यत्र भूर्जत्वचः कुंजरबिन्दुशोणाः व्रजन्ति विद्याधर सुंदरीणाम् अनंगलेख क्रिययोपयोगम् यः पूरयन् कीचकरन्ध्रभागान् यः पूरयन् कीचकरन्ध्रभागान् यः पूरयन् कीचकरन्ध्रभागान् दरीमुखोत्थेन समीरणेन दरीमुखोत्थेन समीरणेन दरीमुखोत्थेन समीरणेन उद्गास्यतामिच्छति किन्नराणाम् उद्गास्यतामिच्छति किन्नराणाम् उद्गास्यतामिच्छति किन्नराणाम् तानप्रदायित्वमिवोपगन्तुम् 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 यः पूरयन् कीचकरन्ध्रभागान् दरीमुखोत्थेन समीरणेन उद्गास्यताम् इच्छति किन्नराणां तान् अप्रदायित्वम् तानप्रदायित्वम् इति एकः शब्दः तानप्रदायित्वम् इव उपगन्तुम् समीरणेन उद्गास्यताम् इच्छति इच्छति इव उपगन्तुम् इच्छति इव उपगन्तुम् इच्छति इव किम् उपगन्तुं तानप्रदायित्वम् उपगन्तुम् इच्छति इव तान् अप्रदायित्वम् इति न तानप्रदायित्वम् तान् इति उच्यते खलु सङ्गीते तान् इति सङ्गीतस्य न तद् विभक्तिः तानं नाम स्थानम् इत्यपि केचन वदन्ति तदेव तानप्रदायित्वम् उपगन्तुम् इच्छति इव केषां किन्नराणां तानप्रदायित्वम् कीदृशानाम् उद्गास्यतां किन्नराणां तानप्रदायित्वम् उपगन्तुम् इच्छति इव किं कुर्वन् पूरयन् कान् कीचकरन्ध्रभागान् पूरयन् केन दरीमुखोत्थेन समीरणेन दरीमुखोत्थेन समीरणेन दरीमुखोत्थेन इदं विशेषणानि विशेषणं दरीमुखोत्थेन इति विशेषणं समीरणं नाम किं वायुः समीरणेन यः
दरीमुखोत्थेन समीरणेन कीचकरन्ध्रभागान् पूरयन् उद्गास्यतां किन्नराणां तानप्रदायित्वम् उपगन्तुम् इच्छति इव। तर्हि किमुच्यते यः नाम यः हिमवतः दरी नाम किं? दरी नाम गुहा। दरी मुखोत्थेन नाम गुहायाः मुखं नाम यत् मुखभागः नाम तस्य यत् ओपनिङ्ग् भवति ततः उत्थितं नाम ततः निर्गतेन समीरणेन नाम वायुना कीचकरन्ध्रभागान्। कीचकः नाम कीचकः वेणवः वेणुः बेम्बू कीचकरन्ध्रभागान् पूरयन् नाम अयं वायुः गुहात् निस्सरति आगत्य कीचक नाम तत्र वेणुषु ये मध्यभागाः तेषु सः निस्सरति। तेषु निस्सरति चेत् किं भवति? ध्वनिरागच्छति। फ्लूट् नाम तदेव खलु। तर्हि समीरणेन कीचकरन्ध्रभागान् सः पूरयन् हिमवान् उद्गास्यतां किन्नराः इदानीं विद्याधराः इति जातं। किन्नराः किन्नराणां कीदृशाम् उद्गास्यतां ते सम्यक् गायनं कुर्वन्ति किन्नराः नाम गन्धर्वविद्यायाः एते सर्वेपि निष्णाताः इति वदन्ति। तर्हि उद्गास्यतां किन्नराणां नाम सम्यक् गानं कुर्वतां किन्नराणां तानत्प्रदायित्वं नाम कीचकरन्ध्रभागान् पूरयन् यः वायुरायाति यः ध्वनिरायाति तेन तेषां तानप्रदायित्वं सः कुर्वन् नाम सः किं यथा इदानीम् उच्यते खलु किं सहवाद्यादयः नाम यदा वोकल् आर्टिस्ट् भवन्ति तस्य इन्स्ट्रुमेण्ट्स् भवन्ति खलु तर्हि प्रकृते फ्लूट् अयं करोति इव। ते गानं कुर्वन्तः भवन्ति चेत् अयं तेषां तानप्रदायित्वं करोति कर्तुं वाञ्छति इव भाति। नाम तथा तादृशां ध्वनिं श्रुत्वा एवं भाति यत् एतद् यत् नाम हिमवान् तत्र एतादृश वायुं कीचकरन्ध्रभागेषु पूरयन् तेषां गानं कुर्वतां सहायं करोति इव। नाम तेषां तानप्रदायित्वं नाम भावस्थानप्रदायित्वम् इत्यभिप्रायः। नाम तेषां किम् अयम् इन्स्ट्रुमेण्ट् वादयति इव भाति इत्यर्थः। इदानीं तस्य गुहा तस्य मुखं नाम मौत् ततः वायुरायाति फ्लूट् भवति इदं सः एव वाद्यं करोति इव। केषां यदा ते गानं कुर्वन्ति तदा अयं वाद्यं वादयति इव भाति। यः तकारान्त पुंलिङ्ग यक्षब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं पूरयन् तकारान्त पुंलिङ्ग पूरयक् शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं कीचकरन्ध्रभागान् अकारान्त पुंलिङ्ग कीचकरन्ध्रभागः शब्दस्य प्रथमा विभक्ति द्वितीया भागान् एवं भागान् द्वितीया विभक्ति बहुवचनान्तं रूपं दरीमुखोत्थेन अकारान्त नपुंसकलिङ्ग समीरणम् इति पुंलिङ्गः वा नपुंसकलिङ्गः? पुल्लिङ्गः समीरणः। अकारान्त पुंलिङ्ग दरीमुखोत्थः शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं समीरणेन अकारान्त पुंलिङ्ग समीरणः शब्दस्य तृतीया विभक्ति समीरणः शब्दः इति न भवेत्। समीरण शब्दस्य केवलं इदं वक्तव्यं किं प्रकृतिः मात्रं प्रातिपदिकमात्रं। समीरण शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं उद्गास्यतां उद्गास्यत शब्दस्य तकारान्त पुंलिङ्ग उद्गास्यत शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं इच्छति इच्छायां धातोः
वर्तमाने लटि प्रथमपुरुषे एकवचनान्तं रूपं किन्नराणां अकारान्त पुंलिंग किन्नर शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं तानप्रदायित्वं अकारान्त नपुंसकलिंग तानप्रदायित्व शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं उपगन्तुम् उपसर्गपूर्वक तुमुन्नन्तम् अव्ययम् कीचकरन्ध्रभागान् कीचकानां रन्ध्रः कीचकरन्ध्रः रन्ध्राणि प्रायः कीचकानां रन्ध्रं कीचकरन्ध्राणि कीचकरन्ध्रं तानि कीचकरन्ध्राणि कीचकरन्ध्राणां भागाः कीचकरन्ध्रभागाः तान् दर्याः मुखं तत्र दरी एव मुखम् इत्यपि स्वीकर्तुं शक्यते दरीमुखात् उत्थितः दरीमुखोत्थः तेन दरीमुखोत्थेन समीरणे तानप्रदायित्वं तानं प्रदातुं शीलमस्येति तानप्रदायी तस्य भावः तानप्रदायित्वम् श्लोकम् यः पूरयन् कीचकरन्ध्रभागान् दरीमुखोत्थेन समीरणेन उद्गास्यतामिच्छति किन्नराणां तानप्रदायित्वमिवोपगन्तुम् किञ्चित् इतोपि किञ्चित् स्वरयुक्ततया कर्तव्यं यः पूरयन् कीचकरन्ध्रभागान् दरीमुखोत्थेन समीरणेन उद्गास्यतामिच्छति किन्नराणां तानप्रदायित्वमिवोपगन्तुम्